वृद्धिरादै च वृद्धिरादै च अदेङ्गुणः अदेङ्गुणः इको गुणवृद्धि इको गुणवृद्धि न धातुलोप आर्धधातुके न धातुलोप आर्धधातुके ङिति च दीधीवे वीटाम् दीधीवे वीटाम् हलोऽनन्तराः संयोगः हलोऽनन्तराः संयोगः मुखनासिकावचनोऽनुनासिकः मुखनासिकावचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णम् तुल्यास्य प्रयत्नं सवर्णम् नाज्झलौ नाज्झलौ ईदूदे द्विवचनं प्रगृह्यम् ईदूदे द्विवचनं प्रगृह्यम् अदसोमात् अदसोमात् शे शे निपात एका जनाङ् निपात एका जनाङ् ओत् ओत् सम्बुद्धौ शाकल्यस्येतावनार्षे सम्बुद्धौ शाकल्यस्येतावनार्षे उञः उञः ऊ ऊ ईदूतौ च सप्तम्यर्थे ईदूतौ च सप्तम्यर्थे दाधाघ्वदाप् दाधाघ्वदाप् आद्यन्तपदे कस्मिन् आद्यन्तपदे कस्मिन् तरप्तमपौघः तरप्तमपौघः बहुगणवतुडति संख्या बहुगणवतुडति संख्या स्नान्ता षट् स्नान्ता षट् डति च तक्तवतु निष्ठा तक्तवतु निष्ठा सर्वादीनि सर्वनामानि सर्वादीनि सर्वनामानि विभाषादिक्समासे बहुव्रीहौ विभाषादिक्समासे बहुव्रीहौ न बहुव्रीहौ न बहुव्रीहौ तृतीया समासे द्वन्द्वे च विभाषा जसि प्रथमचरमतयाल्पार्धकतिपयनेमाश्च प्रथमचरमतयाल्पार्धकतिपयनेमाश्च पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायाम् पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायामसंज्ञायाम् स्वमज्ञातिधनाख्यायाम् स्वमज्ञातिधनाख्यायाम् अन्तरं बहिर्योगोपसंव्यानयोः अन्तरं बहिर्योगोपसंव्यानयोः स्वरादिनिपातमव्ययम् स्वरादिनिपातमव्ययम् तद्धितश्चा सर्वविभक्तिः तद्धितश्चा सर्वविभक्तिः कृन्ने जन्तः क्त्वातो सुन्कसुनः क्त्वातो सुन्कसुनः अव्ययीभावश्च अव्ययीभावश्च शि सर्वनामस्थानम् शि सर्वनामस्थानम् सुडनपुंसकस्य सुडनपुंसकस्य नवेति विभाषा नवेति विभाषा। इग्यणः सम्प्रसारणम्। इग्यणः सम्प्रसारणम्। आद्यन्तौ टकितौ। आद्यन्तौ टकितौ। मिदचोऽन्त्यात् परः। मिदचोऽन्त्यात् परः। एच इघ्रस्वादेशे। एच इघ्रस्वादेशे। षष्ठी स्थाने योगा। षष्ठी स्थाने योगा। स्थानेन्तरतमः। स्थानेन्तरतमः। उरण्रपरः। उरण्रपरः। अलोन्त्यस्य। अलोन्त्यस्य। ङिच्च। ङिच्च। आदेः परस्य। आदेः परस्य। अनेकाल्चित् सर्वस्य। अनेकाल्चित् सर्वस्य। स्थानिवदादेशो नल्विधौ। स्थानिवदादेशो नल्विधौ। अचः परस्मिन् पूर्वविधौ। अचः परस्मिन् पूर्वविधौ। न पदान्तद्विर्वचनपरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु। न पदान्तद्विर्वचनपरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु। द्विर्वचनेचि। द्विर्वचनेचि। अदर्शनं लोपः। अदर्शनं लोपः। प्रत्ययस्य लुक्ष्लुलुपः। प्रत्ययस्य लुक्ष्लुलुपः। प्रत्ययलोपे प्रत्ययलक्षणम्। प्रत्ययलोपे प्रत्ययलक्षणम्। नलुमताङ्गस्य। नलुमताङ्गस्य। अचोन्त्यादिटि। अचोन्त्यादिटि। अलोन्त्यात् पूर्व उपधा। अलोन्त्यात् पूर्व उपधा। तस्मिन्निति निर्दिष्टे पूर्वस्य। तस्मिन्निति निर्दिष्टे पूर्वस्य। तस्मादित्युत्तरस्य। तस्मादित्युत्तरस्य। स्वं रूपं शब्दस्याशब्दसंज्ञा। स्वं रूपं शब्दस्याशब्दसंज्ञा। अणुदित्सवर्णस्य च प्रत्ययः। अणुदित्सवर्णस्य च प्रत्ययः। तपरस्तत्कालस्य। तपरस्तत्कालस्य। आदिरन्त्येन सहेता। आदिरन्त्येन सहेता। येन विधिस्तदन्तस्य। येन विधिस्तदन्तस्य। वृद्धिर्यस्याचामादिस्तद्वृद्धम्। वृद्धिर्यस्याचामादिस्तद्वृद्धम्। त्यदादीनि च। त्यदादीनि च। एङ् प्राचान्देशे। एङ् प्राचान्देशे।